श्रीविघ्नेश्वरस्तुतिः। वसन्ततिलका। सिद्धिप्रियाय शिवकामितनूद्भवाय बुद्धिप्रियाय भुजगाधिपसेविताय भक्तार्तिनाशनिपुणाय फलप्रदाय विघ्नेश्वराय वरदाय नमो नमस्ते। लम्बोदराय वरपङ्कजसंस्थिताय अम्बाप्रियाय अघनाशनपण्डिताय आनन्ददानविभवाय गजाननाय विघ्नेश्वराय वरदाय नमो नमस्ते। भक्तेष्टदाय भवरोगविनाशकाय रक्ताम्बराय रजनीशकलाधराय मुक्तिप्रदाननिपुणाय मुनिस्तुताय विघ्नेश्वराय वरदाय नमो नमस्ते। इष्टार्थदाय शुभमङ्गलदायकाय ईशप्रियाय सकलागमसंस्तुताय विद्याप्रदाय सकलामरसेविताय विघ्नेश्वराय वरदाय नमो नमस्ते। इक्षुप्रियाय विभवक्त्रसुशोभिताय लास्यप्रियाय गुडलड्डुकभक्षकाय गानप्रियाय गणपाय गुणोज्ज्वलाय विघ्नेश्वराय वरदाय नमो नमस्ते। अग्रेश्वराय अगजापतिलालसाय भद्रप्रदाय सकलकार्यसिद्धिदाय नागोपवीतलसिताय मदोत्कटाय विघ्नेश्वराय वरदाय नमो नमस्ते। दूर्वाप्रियाय दुरितार्तिविभञ्जनाय विघ्नान्तकाय शुभलाभफलप्रदाय षट्कोणचक्रनिलयाय वसुप्रदाय विघ्नेश्वराय वरदाय नमो नमस्ते। विद्वत्प्रियाय विभवाय विशारदाय पञ्चाननाय सुमुखाय परात्पराय ज्ञानप्रदाय जयदाय जगन्मयाय विघ्नेश्वराय वरदाय नमो नमस्ते। कल्याणदाय करुणामृतसागराय कैवल्यदानविभवाय कलामयाय स्कन्दाग्रजाय शरणागतवत्सलाय विघ्नेश्वराय वरदाय नमो नमस्ते। धर्मप्रदाय धनधान्यसुखप्रदाय अर्कप्रभाय अगजाननहर्षदाय सर्वात्मकाय सरसीरुहपादुकाय विघ्नेश्वराय वरदाय नमो नमस्ते। ऐश्वर्यदाय हरिकेशमनःप्रियाय पद्मीक्षणाय परिपूर्णफलप्रदाय हत्यादिपापशमनाय गणेश्वराय विघ्नेश्वराय वरदाय नमो नमस्ते। सर्वार्थदाय सकलामयनाशनाय सर्वापदां प्रशमनाय सुपूजिताय सृष्टिस्थितिप्रलयकारणसर्वगाय विघ्नेश्वराय वरदाय नमो नमस्ते।